स्वस्ति नस्तारिषो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु रेखादवा मरुतः कृष्णिर्मातरः सुभञ्जावान विदधे पूजकमयः सूर्यदिक्षसो विस्मेनो देवावसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षगृजतराः स्थिरैरं मे तिष्ठवाकुं सस्तानो विवर्षे महि देव हितं जनायुः शतमिन्न शरदो अन्ति देवाजतरा निश्चकराजरसन्तनूनां मा पुत्रासो चित्रपितरो भवन्ति मानमधियारेरिगदायन्तो द्यौः शान्तिरन्तरिजगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्पृथिवी देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा शान्तिरेति यतो यदा समीहसे ततो नो अभयं पुरुषन्नः गुरुप्रजाभ्यो भयन्नामस्या शान्तिर्भवतु। हाथ जोड़िएगा 16 बार नमस्कार करिएगा नमः बोल करके ओम सिद्ध श्रीमन महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः महेश्वराभ्यां नमः हिरण्यगर्भाभ्यां नमः शनिपुरन्दराभ्यां नमः मातापितृकमलेभ्यो नमः इष्टदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः सर्वेभ्यो श्रीगणपति देवताभ्यो नमो नमः। अभी आपको बोलेगा पुण्यं पुण्याः दीर्घ आयु अस्तु इति भवन्तः ब्रुवन्तु अस्तु पुण्यं पुण्याः दीर्घमायुरस्तु निर्विघ्नमस्तु। गणपति चिन्तयेत्।